श्रीपीताम्बरा बगलामुखी खड्गमाला मन्त्रः। ध्यानम् मध्ये सुधाब्धिमणिमण्डितरत्नवेद्याम् सिंहासनोपरिगताम् परिपीतवस्त्राम् भ्राम्याद्गदाम् करनिपीडितवैरिजिह्वाम् पीताम्बराम् कनकमाल्यवतीम् नमामि। ॐ ह्लीं सर्वनिन्दकानाम् सर्वदुष्टानाम् वाचम् स्तम्भय स्तम्भय बुद्धिम् विनाशय विनाशय अपरबुद्धिम् कुरु कुरु अपस्मारम् कुरु कुरु आत्मविरोधीनाम् शिरोललाटमुखनेत्रकर्णनासिका दन्तोष्ठजिह्वा तालुकण्ठ बाहूदरकुक्षे नाभि पार्श्वद्वय गुह्य गुदाण्ड त्रिकजानुपाद सर्वाङ्गेषु पादादिकेशपर्यन्तम् केशादिपादपर्यन्तम् स्तम्भय स्तम्भय मारय मारय परमन्त्र परयन्त्र परतन्त्राणि छेदय छेदय आत्ममन्त्रयन्त्रतन्त्राणि रक्ष रक्ष सर्वग्रहान् निवारय निवारय सर्वम् अवधिम् विनाशय विनाशय दुःखम् हन हन दारिद्र्यम् निवारय निवारय सर्वमन्त्रस्वरूपिणी सर्वशल्ययोगस्वरूपिणी दुष्टग्रह चण्डग्रह भूतग्रहाकाशग्रह चौरग्रह पाषाणग्रह चाण्डालग्रह यक्षगन्धर्वकिन्नरग्रह ब्रह्मराक्षसग्रह भूतप्रेतपिशाचादीनाम् शाकिनी डाकिनी ग्रहाणाम् पूर्वदिशम् बन्धय बन्धय वाराहि बगलामुखी माम् रक्ष रक्ष दक्षिणदिशम् बन्धय बन्धय किरातवाराहि माम् रक्ष रक्ष पश्चिमदिशम् बन्धय बन्धय स्वप्नवाराहि माम् रक्ष रक्ष उत्तरदिशम् बन्धय बन्धय धूम्रवाराहि माम् रक्ष रक्ष सर्वदिशो बन्धय बन्धय कुक्कुटवाराहि माम् रक्ष रक्ष अधरदिशम् बन्धय बन्धय परमेश्वरी माम् रक्ष रक्ष सर्वरोगान् विनाशय विनाशय सर्वशत्रुपलायनाय सर्वशत्रुकुलम् मूलतो नाशय नाशय शत्रूणाम् राज्यवश्यम् स्त्रीवश्यम् जनवश्यम् दह दह पच पच सकललोकस्तम्भिनि सकललोकस्तम्भिनि शत्रून् स्तम्भय स्तम्भय स्तम्भनमोहनाकर्षणाय सर्वरिपूणाम् उच्चाटनम् कुरु कुरु। ॐ ह्लीं क्लीं ऐं वाक्प्रदानाय क्लीं जगत्त्रयवशीकरणाय सौं सर्वमनक्षोभणाय श्रीमहासम्पत्प्रदानाय ग्लौं सकलभूमण्डलाधिपत्यप्रदानाय दां चिरं जीवने ह्रां ह्रीं ह्रूं क्लां क्लीं क्लूं सौः ॐ ह्रीं बगलामुखे सर्वदुष्टानाम् वाचं मुखम् पदम् स्तम्भय जिह्वाम् कीलय बुद्धिम् विनाशय राजस्तम्भिनि क्रों क्रों श्रीं श्रीं सर्वजनसम्मोहिनि सभास्तम्भिनि स्त्रां स्त्रीं सर्वमुखरञ्जिनि मुखम् बन्धय बन्धय ज्वल ज्वल हंस हंस राजहंस प्रतिलोम इहलोक परलोक परद्वार राजद्वार क्लीं क्लूं ह्रीं ह्रूं। क्रों क्लीं खानि खानि जिह्वाम् बन्धयामि। सकलजन सर्वेन्द्रियाणि बन्धयामि। नागस्वमृगसर्प विहङ्गम वृश्चिकादि महोग्रभूतजातम् बन्धयामि बन्धयामि। लक्ष्मीम् प्रददामि प्रददामि। त्वम् इह आगच्छ आगच्छ अत्रैव निवासम् कुरु कुरु। ॐ ह्रीं बगले परमेश्वरि हों फट् स्वाहा। मूलमन्त्रवता कुर्यात् विद्याम् न दर्शयेत् क्वचित्। विपत्तौ स्वप्नकाले च विद्याम् स्तम्भिनीम् दर्शयेत्। गोपनीयम् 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 प्रयत्नतः प्रकाशनात् सिद्धिहानिः स्याद्वश्यम् मरणम् भवेत्। दद्यात् शान्ताय शान्ताय कौलाचारपरायणः दुर्गाभक्ताय शैवाय मृत्युञ्जयरताय च। तस्मै दद्यात् इमम् खड्गम् स शिवो नात्र संशयः। ज्वल ज्वल हंस हंस राजहंस प्रतिलोम इह लोक परलोक परद्वार राजद्वार। क्लीं क्लूं ह्रीं रूं क्रों क्लीं खानि खानि जिह्वाम् बन्धयामि। सकलजन सर्वेन्द्रियाणि बन्धयामि। नागस्वमृगसर्प विहङ्गम वृश्चिकादि महोग्रभूतजातम् बन्धयामि बन्धयामि। लक्ष्मीम् प्रददामि प्रददामि। त्वम् इह आगच्छ आगच्छ अत्रैव निवासम् कुरु कुरु। ॐ ह्रीं बगले परमेश्वरि हों फट् स्वाहा। मूलमन्त्रवता कुर्यात् विद्याम् न दर्शयेत्।